वक्त्रश्रीसरसीजले तरलितभ्रुवल्लिकल्लोलिते कालिं नादधति कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रति कामाक्ष्याः स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुह्यन्ति तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्खणम् ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलं कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातुकर्दमरुचा कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्पोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसृमरा मूर्ताः प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे बन्धुरदन्तपत्रकुहना व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्खत्प्रसूनायिता कामाक्षि स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितो नासाग्रमुक्तामणिः येषां दीन इवाधिकण्ठमयते हारः करालम्बनम् येषां बन्धुरिवोष्टयोररुणिमा धत्ते स्वयं रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिवोल्लासाय हासाङ्कुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसञ्च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात् पुरः पुररिपोर् आश्लेषणोपक्रमे या ते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठौ वेपयति भ्रुवौ कुटिलयत्यानम्रयत्याननम् तां वन्दे मृदुहासपूरसुषमा एकाम्रनाथप्रियम्
प्रिये। वक्त्रेन्दोस्तव चन्द्रिका स्मितरुचिर्वल्गुस्फुरन्ती सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम्। एतच्चित्रमहर्निशं यदधिकामेषा सदा गाहते बिम्बोष्टद्युमणिप्रभास्वपि च यद्बिम्बोकमालम्बते।